श्री अथ श्रीनारायणीयम् अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्ट्यैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्भ्रामकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदब्दमधुना स्वयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चादिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्झठरं समीयुः तदेदमेकार्णवमास विश्वं तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथम प्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेष्वसूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम् ततस्वदीयादयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेतदम्भोरुहकुड्मलन्ते कलेबरातोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्तत् सम्फुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्धिवातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते नवमं दशकं जगत्सृष्टिवर्णनं स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे
कुतस्त्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षण कुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनतामगाद्रिकसदष्टदृष्ट्यम्बुजा महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहम् कुतस्त्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रहीः शतेन परिवत्सरैर्दृढसमाधिबन्धोलसत्प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमकुटोलसत्कटकहारकेयूरयुं मणिस्फुरितमेखलं सुपरिवीतपीताम्बरं कलाय कुसुमप्रभङ्गलतलोलसत्कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दृष्ट्या दृशोः कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मठाम् इति द्रुहिणवर्णितः स्वगुणबंहिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिल साधनी महि च भक्तिरत्युत्कटे युदीर्य गिरमादधा मुदित चेतसौ वेधसं शतं कृततपास्ततः स खलु दिव्य संवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवद्बलविजृम्भितः पवनपाथसीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वरा त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ दशमं दशकं सृष्टिभेद वैविध्यवर्णनम् वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान् स्तास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दम्
भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च विरिञ्चेत्यादौ रुरोद किल तेन स रुद्रनामा एकादशः वयतया च विभिन्नरूपम् रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदच्यत पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरन्तम् रुद्राभिसृष्ट भयदाकृति रुद्रसङ्घ सम्पूर्यमान भुवनत्रय भीतचेताः मामा प्रजा सृजतपश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा तस्यार्थसर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमं च वाणी विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च वीररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजानन गुणान् चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान् श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकादशं दशकम् सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैः श्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतम् मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनौ विवीक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्त्विति नेमतुस्तान् तदेददाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यातकृपन्यगादीः त्वदीयभृत्यावथ काश्यपातौ
सुरारिवीरा उदितौ उदितौ द्वौ सन्ध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाभिमान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषानिरुन्धान् निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियाक्ष्मां सलिले निमज्य चचार गर्वाद् विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेशयं स्वां भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीना वैकुण्ठप्रवेशवर्णनं जय विजय वर्णनं हिरण्याकशिप हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयं भोः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् आहा विभो जलमहन्यपिबं पुरस्ताद् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणय्य यतोऽस्या नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्ठमात्र वपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजुम्भतास्त्वम् अभ्रे तथा विधमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरगात् सह सूनुभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगज्जितघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुर्भवन्तम् तत्स्तोत्रहर्षलुमना परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरघोणः पूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोतॄन्मुनीन् शिशिरयन्नवतेरित्थत्वम् अन्तर्जलन् तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलङ्कलुषोर्मिमालम् आविश्य भीषणरमेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातु कर्णविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधामदधा सलीलम्
अभ्युद्धरन्नथ धरान् दशनाग्रलग्नमुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्चन् क्रीडावराह वपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनम् भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रयोदशं दशकं हिरण्याक्षवधवर्णनम्। हिरण्याक्षं तावद्वरद भवदन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचेनन्दन्दनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं दितिसुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्राशिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृदविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतो नतगदः नियुद्धेन क्रीडन् घटघटरवुद्घुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे धृतममुं निरुन्ध्या सन्ध्यात प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिन् स्तव खलु गदायान् दिति भुवः गदाघातात् भूमौ झटिति पतितायामहः भोः मृदुस्मेरास्यस्त्वन्दनुजकुलनिर्मूलनचणम् महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमरुषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदं स्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विदितघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम् त्वत्पादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्त्रादपददृशिभिः श्लाघितहतिः तदा त्वामुद्दामप्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नद्वरतनुम् क्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतं चतुर्होतारोघ्रौ सृगपि वदने चोदर इडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते,
नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुर्दशं दशकं कपिलोपाख्यानम्। समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुखन्निनाय। समये खलु तर्ककर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा स्थितसर्गरसो निसर्गरम्यम् भगवं स्वामयुतं समासिषेवे। गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितो लसिताननौ विभो त्वं वपुरा विस्फुरुषे स्म कर्दमाय। स्तुवते पुलकावृताय तस्मै मनुपुत्रीन्दयिता न वापि पुत्रीः। कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः। समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरित नारदोपदिष्टः समगात् कर्दममागति प्रतीक्ष्यम्। मनुनोपरुद्धां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम्। स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या। शतवर्षमथौ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः। वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुको न्यवात्सीत्। निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम्। कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्याम्। वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै। कपिलात्मक वायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात्। इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। पञ्चदशं दशकम् कपिलोपदेशम्। मतिरिह गुणसक्ता बन्धकृत्येष्वसक्ता त्वमृतकृदुपरुन्धे भक्तियोगस्तु सक्ति। महदनुगमलभ्या भक्तिरेवात्र साध्या। कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। प्रकृतिमहदहङ्काराश्च मात्राश्च भूता न्यपिर्दपि दसाक्षी पुरुषः पञ्चविंशः। इति विदितविभागो मुच्यते सौ प्रकृत्या। कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। प्रकृतिगतगुणौघैर्नाजते पुरुषोऽयम्। यदि तु सजति तस्यां तद्गुणास्त्वं भजेरम्। मदनुभजन तत्त्वालोचनैः साप्यपेयात्। कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। विमलमतिरुपात्यैरासनाद्यैर्मदङ्गम् गरुडसमधिरूढं दिव्यभूषायुधाङ्कम्। रुचितुलिततमालं शीलयेतानुवेलम्। कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। मम गुणगणलीला कर्णनैकीर्तनाद्यैः महिसुरसरिदोघप्रख्यचित्तानुवृत्तिः।
भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादि अहः बहुलहिंसा सञ्चितार्थै कुटुम्बम् प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशति हि गृहसक्तो यातनामय्य भक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः युवति जठर खिन्नो जात बोधोऽप्यकाण्डे रसवगलित बोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्येत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाधोपगामी महिनिहितमकामं कर्म तूदक्पथार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्गैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीचाम् परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं त्वद्विधूयामयान्मे गुरुपवनपुरेशा त्वय्युपाधत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।